दीपस्तु देवताय नमो नमः। भूतिपदेवरूपं कर्मसाक्षीरं यावत् सभान्तरिष्यामि तावत् त्वं सुस्थिरो भव। हरि ओम भद्रं भद्रं श्री गणेशाय नमः। हरि ओम भक्तिना इंद्रो वृद्धशरवाः भक्तिनः पूजा विश्ववेदाः स्वस्ति नस्तार्कशो अरिष्टनेमे स्वस्ति नो बृहस्पतिर्दधातु बृहर्षभा मारुतः वृषणिमातरः शुभञ्जापानो भिदते भुजगमयः अग्निधिवामनवः सूरचक्षसो विश्वेनो देवः अवशागमन्यः भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजतराः स्थिरैरङ्गैस्तुष्टुवाक्ंसस्तनो भृत्यशेमहि देवहित जदायुः शतमिति। महेश्वराभ्यां नमः। वाणीहिरण्यगर्भाभ्यां नमः। शचीपुरन्दराभ्यां नमः। माता पितृचरणकमलेभ्यो नमः। इष्टदेवताभ्यो नमः। कुलदेवताभ्यो नमः। स्थानदेवताभ्यो नमः। ग्रामदेवताभ्यो नमः। वासुदेवताभ्यो नमः। सर्वेभ्यो देवेभ्यो नमः। सर्वेभ्यो ब्राह्मणेभ्यो नमः। सर्वेभ्यो तीर्थेभ्यो नमो नमः। विषवेशं Thank you.